ॐ सत्यदेवाय नमः ॐ सत्यात्मने नमः ॐ सत्यभूताय नमः ॐ सत्यपुरुषाय नमः ॐ सत्यनाथाय नमः ॐ सत्यसाक्षिणे नमः ॐ सत्ययोगाय नमः

ॐ सत्यपवित्राय नमः ॐ सत्यमङ्गलाय नमः ॐ प्रजापतये नमः ॐ सत्यविक्रमाय नमः ॐ सत्यसिद्धाय नमः ॐ सत्याच्युताय नमः ओम सत्यवीराय सत्यधर्माय नमः ओम सत्याग्रजाय नमः ओम सत्यसंतुष्टाय नमः सत्यसंतुष्टा सत्यवरहाय नमः ओम सत्यपारायणाय नमः ओम सत्यपूर्णा नमः ॐ सत्योषधाय नमः ॐ सत्यशाश्वताय नमः ॐ सत्यप्रवर्तनाय नमः ॐ सत्यविभवे नमः ॐ सत्यज्येष्ठाय नमः ॐ सत्यश्रेष्ठाय नमः ॐ सत्यविक्रमिणे नमः ॐ सत्यधन्विने नमः ॐ सत्यमेधाय नमः ॐ सत्याधीशाय नमः ॐ सत्यकृतवे नमः ॐ सत्यकालाय नमः ॐ सत्यवत्सलाय नमः ॐ सत्यवसवे नमः ॐ सत्यमेघाय नमः ॐ सत्यरुद्राय नमः ॐ सत्यब्रह्मणे नमः ॐ सत्यामृताय नमः ॐ सत्यवेदाङ्गाय नमः ॐ सत्यभोक्त्रे नमः ॐ सत्यशुचयै नमः ॐ सत्यार्चिताय नमः ॐ सत्येन्द्राय नमः ॐ सत्यसङ्गराय नमः ॐ सत्यस्वर्गाय नमः ॐ सत्यनियमाय नमः ॐ सत्यमेधाय नमः ॐ सत्यवेद्याय नमः ॐ सत्यपीयूषाय नमः ॐ सत्यमायाय नमः ॐ सत्यमोहाय नमः ॐ सत्यसुरानन्दाय नमः ॐ सत्यसागराय नमः पसे नमः ॐ सत्यसिंहाय नमः ॐ सत्यमृगाय नमः ॐ सत्यलोकपालकाय नमः सत्यस्थिताय नमः ॐ सत्यदिक्पलकाय नमः ॐ सत्य धनुर्धराय नमः सत्याम्बुजाय नमः ॐ सत्यवाक्याय नमः ॐ सत्यगुरुवे नमः ॐ सत्यन्यायाय नमः ॐ सत्यसाक्षिणे नमः ॐ सत्यसंवृताय नमः ॐ सत्यसम्प्रदाय नमः ॐ सत्यवाह्नये नमः ॐ सत्यवायुवे नमः ॐ सत्यशिखराय नमः ॐ सत्यनन्दाय नमः ॐ सत्याधिराजाय नमः ॐ सत्यश्रीपादाय नमः ॐ सत्यगुह्याय नमः ॐ सत्योदराय नमः ॐ सत्य उदयाय नमः ॐ कमलाय नमः ॐ नालाय नमः सत्य अस्ताय नमः ॐ सत्यभावे नमः मुखाय नमः जिह्वाय नमः

ॐ सत्य बामरकाय नमः ॐ सत्य गृह रूपिने नमः ॐ सत्य नमः इति सत्यनारायणः अष्टोत्तर शतनामा ಸತ್ಯನಾರಾಯಣ ಸ್ವಾಮಿಯ ನೂರ ಎಂಟು ಸುಂದರ ಹೆಸರುಗಳು ಅಷ್ಟೋತ್ತರ ಶತನಾಮಾವಳಿಯನ್ನು ಕೇಳುವುದರಿಂದ ಲಕ್ಷ್ಮೀನಾರಾಯಣರ ಕೃಪಾ ಕಟಾಕ್ಷ ಸದಾಕಾಲ ನಮ್ಮ ಮೇಲಿರುತ್ತದೆ ಹಣಕಾಸಿನ ಸಮಸ್ಯೆ ದೂರವಾಗುತ್ತದೆ ಅಷ್ಟೇ ಸತ್ಯನಾರಾಯಣ ಸ್ವಾಮಿ ಪೂಜೆಯ ಸಮಯದಲ್ಲಿ ಕೂಡ ಪಠಿಸಬಹುದಾಗಿದೆ ತಪ್ಪದೆ ನೀವು ಕೂಡ ಈ ಶ್ರೀ ಸತ್ಯನಾರಾಯಣ ಅಷ್ಟೋತ್ತ ಶತನಾಮ ಕೇಳಿ ಪಠಿಸಿ ಈ ಒಂದು ವಿಡಿಯೋನ ಕೊನೆಯವರೆಗೂ ನೋಡಿದ್ದಕ್ಕೆ ನಿಮ್ಮೆಲ್ಲರಿಗೂ ಪೂರ್ವಕ ಧನ್ಯವಾದಗಳು ಓಂ ಶ್ರೀ ಸತ್ಯನಾರಾಯಣ